सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम्। अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराहकल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः दक्षिणायनः शरत् ऋतुः आश्विनमासस्य पूर्णिमातिथिः सौरवासरश्च पवित्रकुमारपूर्णिमा जुगाप्त पञ्चविंशत्यधिक एकपञ्चाशत्शतं विक्रमसंवत् 80-द्विसहस्रम् अक्टोबर् मासस्य 28 तारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। ଯେତେବେଳେ ଜୀବନ ସମ୍ବନ୍ଧୀୟ ଶୋକ ଏବଂ ଚିନ୍ତା ତୁମକୁ ଗ୍ରାସ କରୁଛି, ସେତେବେଳେ ଆପଣ ଆନନ୍ଦ ସ୍ୱରୂପ ଆତ୍ମାର ଗୁଣଗାନ କରି ସେସବୁକୁ ବିଦା କରିଦିଅନ୍ତୁ।